केन्द्रीय संस्कृत विश्वविद्यालयस्य राजीव गांधी परिसरेऽस्मिन् भौगोलिक आधारेण कविसमयानुशीलनम् इति विषयमधिकृत्य साहित्य विद्याशाखा द्वारा आयोजितायाः अस्याः 5 दिवसव्यापिन्याः राष्ट्रीय कार्यशालायाः द्वितीय दिवसस्य प्रथमसत्रेऽस्मिन् भवतां समेषामपि हार्दिकं स्वागतं, वन्दनम्, अभिनन्दनम्। पुनः सत्रेऽस्मिन् विशेषज्ञरूपेण उपस्थिताः वर्तन्ते अस्माभिः सुपरिचिताः कविकर्मकुशलाः विद्वांसः आदरणीयाः सूर्य हेब्बार महोदयाः। पठनवेला अतिक्रामति, अतः अधिकं समयं न स्वीकरोमि। साक्षात् तानेव अहम् अनुरुन्द्य यत् स्वकीय व्याख्यानेन अस्मान् अनुगृह्णन्त्विति। ह्यः वयम् उपमालङ्कारे कविसमयः इति विषयं किञ्चित् श्रुतवन्तः। तद्विषये कांश्चन अधिकान् विचारान् अद्य पश्यामः। तत्सम्बद्धमेव देवता स्तुतिं कृत्वा मङ्गलाचरणमपि कुर्मः। अतः एकः श्लोकः मया आदौ लिखितः। कमलम् उपमानरूपेण भवति, उपमेयत्वेन हस्त पाद मुखानि इति कल्प्यन्ते, कदाचित् नेत्रमपि कल्प्यते। अस्मिन् श्लोके तन्नास्ति। पठामः एकवारं। करारविन्देन पदारविन्दम् सपुत्रस्य पुटे शयानं बालं मुकुन्दं मनसा स्मरामि। रूपकालङ्कारः स्यात्, परन्तु सादृश्यम् अस्ति अत्र। उपमानम् उपमेयः इति भावः अस्ति। कमलम् इत्यस्मिन् अर्थे किं पदं प्रयुक्तम् अस्मिन् श्लोके? कमलम्, अरविन्दम् इति। करः एव अरविन्दं, करारविन्दम्। करः इति उपमेयः, अरविन्दम् अथवा कमलम् इति उपमानम्। एवमेव वदामः चेत् अग्रे पदारविन्दम् इत्यत्र पद इति पादस्य पर्यायपदं। पादः इति उपमेयं वा उपमानं वा? पादः उपमेयः, उपमानम् अरविन्दम् इति। मुखारविन्दे इत्यत्र पश्यामः चेत् मुखम् इति उपमेयम् उपमानम्। साधारणधर्मः कोऽपि न उक्तः, परन्तु सुन्दरम् इति भवितुम् अर्हति। कोमलं वा इति किमपि वयं कल्पयितुं शक्नुमः। एवं सादृश्यं भवति कविसमये। कवयः शरीरस्य अवयवान् दृष्ट्वा भूमौ यानि कानिचन वस्तूनि सन्ति चेत् तेषां शरीरावयवानाम् उपमानत्वेन प्रयुञ्जते। शरीरावयवाः उपमेयाः भवन्ति, एवं वस्तूनि अन्यानि उपमानानि भवन्ति इति उपमेय उपमान भावः अस्ति। तद्वयम् अग्रे द्रक्ष्यामः। अन्यम् एकं श्लोकं पठामः। तत्र शृङ्गाररसः अस्ति। एवमेव बिम्बफलम् इति यत् फलम् अस्ति तत् अधरपाटलयोः उपमानम् इति उक्तमस्ति। एकवारम् एतद् ध्वन्यालोकादिषु वर्तते। ये ग्रन्थं पठितवन्तः ते जानन्ति। पठामः। अतः शिखरिणि क्वनु नाम कियच्चिरं किमभिधा। एवम् अत्र शुकशावकः बिम्बफलं दशति इत्यर्थः। कीदृशं बिम्बफलम् इत्यस्य विशेषणमस्ति। कीदृशं बिम्बफलं? पाटलं। कीदृशपाटलं? तवाधरपाटलं। नायकीं नायकः वदति, भवत्याः अधरस्य यः पाटलवर्णः अस्ति तादृशः पाटलवर्णः बिम्बफलस्य अपि अस्ति।
वर्णसाम्यात् तादृशं बिम्बफलं शुकशावकः दशति। दशनावसरः शुकशावकेन लब्धः, परन्तु मया तु दशनावसरः न लब्धः इति। अतः सः पृच्छति आरम्भे, कस्मिन् शिखरे तपः यदा आचरन्ति गृहे उपविश्य तपः न आचरन्ति, परन्तु यत्र निर्जनप्रदेशः भवति पर्वतशिखरादि तत्र गत्वा तपः आचरन्ति। कीदृशे शिखरे, शिखरिणि इत्युक्ते पर्वते, शिखरी इत्युक्ते पर्वतः, शिखरिणि पर्वते, कीदृशे पर्वते किं तपः भवान् आचरितवान् तदहमपि आचरितुम् इच्छामि, यतोहि तस्य बिम्ब फलसदृशस्य अधरपाटलस्य दशने भाग्यं वररूपेण मम प्राप्यते इति नायकः नायिकां वदति। अत्र तर्हि उपमानं किम्, उपमेयं किम्? बिम्बफलम्, उपमेयम्, अधरपाटलम् अथवा अधरम् इति स्वीकुर्मः चेत् अधरः उपमेयः इति वक्तुं शक्यते खलु। अधरः उपमेयः, बिम्बफलम् उपमानम् इति। अधिकगुणः वर्तते इत्यतः वा? किं? न्यूनगुणम् उपमेयः, अधिकगुणम् उपमानम् इति। सत्यं सत्यम्, आम् तथैव। सामान्यतः यस्य वर्णनं क्रियते तद् उपमेयं भवति, अथवा यस्य सादृश्यम् उच्यते तद् उपमानं भवति। इदानीं कस्य बिम्बफलस्य सादृश्यम् अधरस्य उक्तमस्ति इति अस्ति इति कारणेन उपमेय उपमानभावः। एवं शरीरावयवेषु बहुषु कवयः बहूनि प्रसिद्धानि उपमानानि प्रयुञ्जते। एतत् पश्यामः। पश्यतु अत्र अस्ति। कमलम् इति यदि उपमानं भवति तर्हि हस्तः, पादः, मुखं, नेत्रम् इति उपमेयं भवति। घटः अथवा गजकुम्भस्थलम् अथवा चक्रवाकः उपमानं भवति, स्तनः उपमेयः भवति। एवम् उपमानोपमेयभावः शरीरावयवेषु वर्तते। तस्य भूमौ विद्यमानानि विभिन्नानि वस्तूनि उपमानत्वेन भवन्ति इति। उदाहरणार्थं कमलं मुखम् अथवा हस्तः इति स्वीकुर्मः। हस्तः कमलम् इव कोमलः। एकं सम्पूर्णं वाक्यम् अहम् उक्तवान्। किं वाक्यं? हस्तः कमलम् इव कोमलः इति। सामान्यतः सादृश्यालङ्कारवाक्यम् इत्युक्ते चत्वारः अंशाः भवेयुः। के ते अंशाः भवन्तः वक्तुं शक्नुवन्ति वा? उत्तमं, वदतु। उपमानम्, उपमेयं, साधारणधर्म, उपमवाचक। उपमावाचक। इदानीं हस्तः कमलम् इव कोमलः इत्यत्र वाचकः शब्दः कः अथवा उपमावाचकः? इव शब्दः। एवं साधारणधर्मः कः? साधारणधर्मः यदा उच्यते प्रायेण त्व प्रत्ययं योजयित्वा वदामः। कोमलत्वं साधारणधर्मः। उपमेयम् अथवा उपमेयः कः? हस्तः। उपमानं कमलम् इति। एवं चत्वारः अंशाः सन्ति, वयं ज्ञातवन्तः। इदानीं भवन्तः वदन्तु पादः इति अस्ति। पादः कमलम् इव मनोहरः इति वदामि। पादः कमलम् इव मनोहरः। बालकाः वदेयुः उपमानं किम्? कमलम्। उपमेयः साधारणधर्मः मनोहरत्वम्। उपमावाचकः अथवा वाचकः शब्दः इव इति। कमलं यथा तथा मुखं सुन्दरम्। यथा कमलं तथा मुखं सुन्दरम् इति उच्यते चेत् पृष्ठतः विद्यमानाः बालकाः वदन्तु उपमानं किम्?
कमलम् उत्तमम् उपमेयं मुखं साधारणधर्मः सुन्दरत्वं वाचकशब्दः उच्चैः वदतु यथा इति वाचकशब्दः एवम् इदानीं नेत्रं कमलं कमलसदृशं विकसितम् इति स्वीकुर्मः चेत् नेत्रं कमलसदृशं विकसितं पृष्ठतः विद्यमाना बालिकाः वक्तुम् अर्हन्ति वा? उत्तमं कमलम् उपमानं सदृश इति वाचकः शब्दः साधारणधर्मः विकसितम् इति अन्य अंशान् जानन्ति कुत्रचित् एतेषु किमपि एकं वयं लोपं कर्तुमपि शक्नुमः यथा मुखसदृशं कमलसदृशं मुखम् इति वदामः चेत् किं नास्ति तत्र साधारणधर्मः नास्ति इति एवं सर्वं वक्तुं शक्नुमः। भवतु इदानीं वयं प्राथमिकस्तरे स्मः अतः सर्वान् अंशान् उपयुज्य उदाहरणार्थं भ्रमराः इति अस्ति उपमानरूपेण अत्र अस्ति खलु भ्रमराः केशाः अथवा कटाक्षाः उपमेयत्वेन सन्ति। भ्रमराः इत्यत्र भ्रमरपङ्क्तिः इत्यपि योजयितुं शक्यते अतः केशाः भ्रमरपङ्क्तिः इव कृष्णवर्णीयाः केशाः भ्रमरपङ्क्तिः इव कृष्णवर्णीयाः उपमेयं किम् केशाः उत्तमम् उपमानं साधारणधर्मः कृष्णवर्णत्वम् इति वाचकः शब्दः इव इति एवं भिन्नं भिन्नं स्वीकृत्य चन्द्रः अस्ति गजगमनं हंसगमनम् अस्ति तत् स्वीकृत्य वयं वाक्यानि रचयामः। वाक्यरचनसमये चत्वारः अपि अंशाः भवेयुः इति एकः विचारः। तत्र वाचकशब्दस्थाने वयं विभिन्नपदानि उपयोक्तुं शक्नुमः। कानि पदानि? सदृश, तुल्य, इव, यथा, कल्प, सन्निभ, संमित, निभ एतादृश बहूनि शब्दानि सन्ति खलु। विभिन्न पदानि उपयुज्य वाक्यद्वयं लिखामः। चत्वारः अपि अंशाः भवेयुः, वाक्यद्वयं भवेत्। उदाहरणं भवतां पुरतः अस्ति कथं लेखनीयम् इति। वाक्यद्वयं लिखामः सर्वेपि, तदनन्तरं पठामः। चंद्र इव ते मुखं सुंदरम। उत्तमम्। अत्र उपमानं चंद्रः। तत् मास्तु, द्वितीयवाक्यं पठतु। न लिखितम्। राहुल लिखितवान् वा? पठतु। सुंदरी हंस एव मंदं मंदं चलति। कृष्णस्य नेत्रं भ्रमरसदृशम् अस्ति। उत्तमम्। नेत्रं भ्रमरसदृशं भवतु। चञ्चलम् इति तत्र साधारणधर्मः नास्ति।
भवतु। बालिकासु काचित् एका पठति चेत् अग्रे गच्छामः। इतोपि बहवः अवयवाः सन्ति शरीरस्य, तद्विषयेपि अस्माभिः लेखनीयम्। अतः एतत् रेडिमेड् वाक्यं, किमपि नूतनं नास्ति। उत्तमं, हंसीव गच्छति। एतदेव। अग्रे गच्छामः। अत्र कतिपय पदानि सन्ति। एतत् स्वीकृत्य वाक्यद्वयं रचयामः। विभिन्न वाचकशब्दान् अपि योजयितुं शक्नुमः। एकमेव भवेत्, इव इत्येव भवेत् इति नास्ति। न भवत्वा भवान् उक्तवान् किल, अन्ये वदन्तु। आचार्यः, हा, स्मरबाणाः इव ते कटाक्षाः इति भवति वा? ताः कटाक्षाः। भवति। साधारणधर्मः कोऽपि योजयितुं शक्यते वा? सम्यगेव। हा? अस्तु, आह्लाद्यते, आस्वाद्यते, परन्तु तीक्ष्णाः इति भवति चेत् सम्यक्, इतोपि सौन्दर्यम् अधिकं भवति। वदतु, भवती यद् लिखितवती। मैक् आन् कृत्वा पठतु, सर्वे श्रोतुमर्हन्ति। तस्याः कटाक्षाः स्मरबाणसदृशाः हृदये घातं करोति हृदये घातं कुर्वन्ति। कटाक्षाः खलु। द्वितीयवाक्यं न लिखितं। एकमेव लिखितवन्तः सर्वे, अतः द्वयम् इति लिखितवान्। अत्र सप्तपदानि सन्ति, तथापि द्वयम् इत्येव उक्तवान् अहम्। सप्त अपि लिखन्तु इत्युक्ते 11 अत्रैव भवति तर्हि। अस्तु, द्वयं ये लिखितवन्तः ते पठन्तु। राहुल पठितवान् द्वयमपि। चैत्र पठतु पठतु तर्हि, चिन्ता नास्ति, पठतु। रोमाणि कण्टकसदृशं भाति। कण्टकसदृशानि घातयन्ति। द्वितीयवाक्यं सौन्दर्याः नेत्रं हरिणनेत्रवत् चञ्चलं वर्तते। उत्तमं, सम्यक् अस्ति खलु। सुन्दर्याः नेत्रं हरिणनेत्रवत् चञ्चलम् अस्ति। पुरुषेषु अथवा बालकेषु केपि
न सन्ति वा तेषाः? वदति वा सा? केऽपि बालकेषु वदन्ति वा? नो चेत् अग्रे गच्छामः वा अथवा पृष्ठतः गच्छामः वा? पुनः उपमालङ्कारः इति आरभ्य भवन्तः जानन्ति इति कारणेन एकैकं वाक्यं लिखतु इति अहम् उक्तवान्। भवान् नवीनः खलु? कृष्णवर्णीय युतकधारी नाम किं भवतः? सोमप्रकाश। पठति वा? हाँ, एकमेव। हरिणमेव, हरिणनेत्रमेव। किं हरिणनेत्रमेव दृश्यते? साधारणधर्मं न वदति, साधारणधर्मं स्वयं चिन्तयन्तु। साधारणधर्मलुप्तामेव उक्तवान्। भवतु, अत्र सर्वरसेषु भवति, केवल शृङ्गाररसे एव एतादृशानि उदाहरणानि भवेयुः इति नास्ति। उदाहरणार्थम् उरः इति अस्ति। उरः इत्युक्ते वक्षस्थलं। वीरस्य वक्षस्थलं कवाट इव दृढम् इति वयं कर्तुं शक्नुमः। एवं रोमाणि कण्टकानि इव तीक्ष्णाः सन्ति इत्येतत् सर्वं वयं वक्तुं शक्नुमः। अस्तु, यदि लिखन्तः सन्ति लेखनं स्थगयन्तु। पूर्वमेव स्थगितवन्तः चेत् चिन्ता नास्ति, अग्रे गच्छामः। वयं काव्यं यदा पठामः अथवा कविसमयानाम् अवलोकनं कुर्मः तदानीं केषाञ्चन शब्दानां पुनः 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 उपयोगं कुर्मः, विशिष्य शृङ्गाररसे वीररसे च। तानि एव पदानि पुनः पुनः आगच्छन्ति। अतः तादृशानि पदानि वयं पश्यामः। कमलम् इति एकं पदमस्ति। भवन्तः श्रुतवन्तः वा? कमलम् इति। तस्य पदस्य पर्यायपदानि भवन्तः अन्यानि कानि जानन्ति? अरविन्दम्, उत्तमम्। जलजः न, जलजम्, पद्मम्, सरोजम्, सरसिजम्। पश्यतु, तदेव अहं वक्तुम् उद्युक्तः। कमलस्य पर्यायपदानि जलपर्यायानाम् आधारेण काव्ये प्रयुज्यन्ते, ज इति योजनेन। उदाहरणार्थं कथम्? अत्र पश्यतु, एतद् जलपर्यायपदानि अमरकोशे एतानि उक्तानि सन्ति। आपस्त्री भूम्निवार्वारी, पठतु। सलिलं कमलं जलम्। अत्र जः इति अथवा जम् इति योजनेन कमलम् इति अर्थः भवति। यथा अप् जम् अब्जम्, वारिजम्, जलजम्। सर्वत्रापि प्रसिद्धिः नास्ति, परन्तु प्रसिद्धिः बहुत्र अस्ति। तादृश प्रसिद्ध पदानि झटिति, इदानीम् अहम् अधिकसमयं न ददामि, भवन्तः पञ्च लेखितुं शक्नुवन्ति वा? कमलस्य पर्यायपदानि जकारान्तानि, इत्युक्ते ज इति अन्ते भवेत्, ज इति अन्ते भवति, जम् इति अन्ते भवति। तादृशं झटिति लेखनीयं। पञ्च पदानि अर्धनिमेषे लेखनीयं। 5 सेकेण्ड् मध्ये एकैकं पदम्। तत् प्रसिद्धं स्यात्, एवमेव योजनं न। पठतु शीघ्रम्। अम्बुजं, पयजं, वदामि अनन्तरं, पठतु। सलिलजं, जलजं, वारिजं। पयजम् इति नास्ति, सकारान्तः शब्दः।
पयोजम् इति भवति, परन्तु तथा बहु प्रसिद्धिः नास्ति तस्य। पाथोजम् इति तु अस्ति। अग्रे अन्ये वदतु। वारिजम्, उत्तमम्। इतः वामभागतः, मम वामभागतः। विधात्री लिखितवती वा? पठतु। अम्बुजम् इति पदानि एवं कस्य कमलम् इत्यस्य पर्यायपदानि भवन्ति। एवमेव मेघः इत्यस्य पर्यायपदानि एतानि भवितुम् अर्हन्ति। यथा जलजम्, एतद् कस्य? कमलम् इत्यस्य। जलजम्, नीरजम्, अम्बोजम्, अम्बुजम्, वनजम्, सरसिजम्, सरोजम्, पाथोजम्, अब्जम्, वारिजम्, एतत् सर्वमपि प्रसिद्धम् अस्ति। तथैव मेघस्य पर्यायपदानि यदा वयं वदामः तदानीं सामान्यतः पदत्रयं, तद् व्याकरणदृष्ट्या कथम् इति सर्वं मास्तु अस्माकं, परन्तु एतत् त्रयं योजयामः चेत् मेघः इति अर्थः भवति। अतः श्लोकमध्ये, पद्यमध्ये यत्र कुत्रापि एतादृशपदानि आगच्छन्ति चेत् वयम् अवगन्तुं शक्ष्यामः। इतः परं दः, धः, धरः इति। दः, धः, धरः। जलपर्यायपदानि पूर्वं योजनीयानि। यथा वारिदः, जलदः, जलधरः, वारिधरः, अम्बुदः, अम्भोदः, अम्भोधः इति सर्वम्। एतत् कथं भवति? दः इति अस्ति, वारि ददाति इति वारिदः इति। एवं दधाति इति अस्ति, धा इति धातुः। दधाति इत्यस्य अर्थः संगृह्णाति, स्वस्य समीपे स्थापयति, रक्षति इत्यर्थः। अतः वारि दधाति इति वारिधः अथवा अम्भोधः इति वदामः। अतः अल्पप्राणः अपि शुद्धः, महाप्राणः अपि शुद्धः, दोषः नास्ति। धरः इति अस्ति, धरः इत्यस्य धरति इति धरः, जलस्य धरः जलधरः इति। एवं वयं व्युत्पत्तिं कल्पयितुं शक्नुमः। तथा पश्यामः चेत् पुनः एकवारं जलस्य पर्यायपदानि पठामः। आपस्त्री, शम्बरम् इति। एवं इदानीं लिखन्तु। दः इत्यस्य उदाहरणद्वयं, धः इत्यस्य उदाहरणद्वयं, धरः इत्यस्य उदाहरणद्वयं। सर्वस्यापि अर्थः कः भवेत्? मेघः इति भवेत्। किञ्चित् प्रसिद्धं स्यात् तादृशम्। षट् पदानि लिखितानि वा? केनापि? पठतु। कमलधरा इति सर्वं बहु प्रसिद्धं नास्ति, तथापि भवितुम् अर्हति, चिन्ता नास्ति। श्रीजा अस्ति वा? ज्ञातवन्तः। सकारान्तपदं पाथः, पयः इति आगच्छति चेत् पयोधरः, पाथोधः इति सर्वं भवति इति। उत्तमं। वामभागे केऽपि न वदन्तः सन्ति?
जटाधरः जटा वा गंगा जटाधरः शिवः गंगाधरः शिवः। अहं किम् उक्तवान् मेघपर्यायपदानि आवश्यकानि इति। धर इत्यस्य बहु अस्ति, जटाधर किं गंगाधर इत्यादिकम्। अत्र न लिखितानि। अब्जं मेघो वारिवाहः तद् खलु। जलस्य जानन्ति, तदन्ते दः धः इति योजनीयम्। अत्रैव सन्ति। हा, धरा धरः इत्यपि अस्ति, उत्तमम्। भवतु, इतः कोऽपि वदति चेत् उत्तमम् इति किञ्चित् प्रतीक्षां कृतवान्, परन्तु न उक्तवान्। अग्रे वदेयुः, पश्यामः। एतद् उत्तमम्। एवम् एवम् एवं वारिदः जलदः जलधरः वारिधरः इति भवति इति। समुद्रस्य पर्यायपदानि जलपर्यायाणाम् आधारेण बहूनि सन्ति। अत्र कदाचित् अस्माकम् अवगमनं न भवति। यदा काव्यमध्ये एतद् आगच्छति तस्य शब्दस्य अर्थः कः इति शङ्का भवति। अतः कतिचन पदानि वयं धिः अथवा निधिः इति योजनेन कर्तुं शक्नुमः। उदाहरणार्थम् अम्बुधिः, वारिधिः, अम्बुनिधिः, जलनिधिः इति सर्वम् अस्ति। एकवारं जलस्य पर्यायपदानि पुनः पठामः। आपस्त्री भूम्नि इदानीं समुद्रस्य पर्यायपदानि रचयामः जलस्य आधारेण। किं योजनीयम्? धिः अथवा निधिः इति योजनीयम्। 4 रचयन्तु, पर्याप्तम्। भवति शरधिः। शरम् इति जलम् इति अस्ति, अत्र न उक्तं तावत्। अस्ति वा? ये न उक्तवन्तः ते वदन्तु, पश्यामः, शृणुमः तेषां मुखतः अपि। उदधिः शरदिः अब्धिः जलनिधिः। उत्तमम् उत्तमम्। पूजा वदति वा? शरदि। एवं भवन्तः जानन्ति, लिखितवन्तः चेत् शीघ्रं वदन्तु, नो चेत् भवन्तः न लिखितवन्तः इति भ्रमे अहं भवामि, अग्रे गन्तुं न शक्यते। अतः अस्तु, अग्रे गच्छामः। इदानीम् एतानि 3 पदानि, कमलपर्यायपदानि, मेघपर्यायपदानि, जलपर्यायपदानि काव्येषु बहुधा आगच्छन्ति। विभिन्नपदानि भवन्ति। तेषां पदानाम् अर्थं वयम् एतद्वारा अवगन्तुं शक्नुमः। बहु सरलमस्ति। अग्रे कमलकुमुदयोः सूर्यचन्द्रयोः च मध्ये एतत्तु अहं लिखितवान्, तद् विवरणं न करोमि। दः दः धरः इति योजनेन मेघः इति भवति। धिः नितिः इति योजनेन समुद्रः इति भवति। जः इति योजनेन अथवा जम् इति योजनेन कमलम् इति भवति इति। कस्य? जलपर्यायपदानाम् इति। कमलकुमुदयोः सूर्यचन्द्रयोः च सम्बन्धः वर्णितः। सूर्यः कस्य मित्रं? कमलस्य मित्रं। कस्य शत्रुः? कुमुदस्य शत्रुः। ज्योतिषशास्त्रे ग्रहाणां शत्रवः भिन्नाः, मित्राणि भिन्नानि सन्ति, परन्तु अस्माकं साहित्ये कमलमित्रं सूर्यः अथवा कमलसखः इति उच्यते। एवं कुमुदस्य शत्रुः चन्द्रः कुमुदसखः।
रात्रौ यद् विकसति तस्य सखः, एवं कमलस्य शत्रुः। भवतु, एकः श्लोकः अस्ति, बहवः श्लोकाः एतादृशाः सन्ति, अहम् एकं लिखितवान्। कुमुदान्येव शशाङ्कः सविता किमस्ति बोधयति पङ्कजान्येव वशिनां हि परपरिग्रह संश्लेष पराङ्मुखी वृत्तिः। एतत् भवन्तः पठितवन्तः, अतः कुतः इति वदेयुः। कस्मात् ग्रन्थात्? कुमुदान्येव शशाङ्कः सविता बोधयति पङ्कजान्येव वशिनां हि परपरिग्रह संश्लेष पराङ्मुखी वृत्तिः। कश्चित् आगत्य मां, काचित् आगत्य मां स्वीकरोतु इत्युक्ते भवती मदीया न। यथा सूर्यः कमलानि एव विकासयति, कुमुदानि न विकासयति, चन्द्रः कुमुदानि एव विकासयति, कमलानि न विकासयति। एवं ये वशीनः भवन्ति, इंद्रिय निग्रहवन्तः भवन्ति, ते तु अन्येषां समृद्धिं न कुर्वन्ति। अन्येषां नाम ये मदीयाः न, तादृशानां ग्रहणं न कुर्वन्ति, परिग्रहणं न कुर्वन्ति। कस्मिन् ग्रन्थे अस्ति, कः उक्तवान्? निश्चयेन भवन्तः पठितवन्तः इति मन्ये। सत्यं वदतु। न, साहित्यदर्पणे न स्यात्। आम्, उत्तमं। कः वदति अभिज्ञानशाकुन्तले? दुष्यन्तः शकुन्तलां वदति। एवं पञ्चमाङ्कः न पठितः वा भवद्भिः तर्हि? समग्र अभिज्ञानशाकुन्तलं बहुभिः पठितं खलु अत्र। कदाचित् शास्त्री प्रथमवर्षीयैः न पठितं स्यात्, शास्त्री द्वितीयवर्षे एव पाठ्यक्रमे अस्ति खलु तद्। आम्, एवं अत्र अभिज्ञानशाकुन्तले एवम् उक्तमस्ति। एवं बहुत्र बहवः श्लोकाः सन्ति। तर्हि वैरं, सूर्यस्य वैरी कः? कुमुदं। चन्द्रस्य वैरी कमलः, कमलम् इति। एवं कमलकुमुदयोः विषये उक्तमस्ति। इदानीं किञ्चित् पक्षिणां विषये जानीमः। एते त्रयः पक्षिणः सन्ति अस्माकं साहित्ये। एतेषां विषये सर्वदा अस्माकं सन्देहः भवति। पक्षिणां दर्शनं भवेत् इति नास्ति, तेषां स्वभावः कः इति अस्माभिः ज्ञातव्यं। कविसमयविषये एतत्तु बहु प्रमुख अंशः। एते त्रयः पक्षिणः बहु प्रसिद्धाः। त्रयाणामपि नामानि चकाराद् आरभ्यते। चकारादीनि पक्षिणः, चकारादयः पक्षिणः, चक्रवाक, चातक, चकोराः। चक्रवाकः, चातकः, चकोरः इति। चक्रवाकस्य किं वैशिष्ट्यम्? एतदपि अभिज्ञानशाकुन्तले अस्ति, तृतीय अंकस्य अन्ते। चक्रवाकः किं करोति, अथवा कीदृशः सः, तस्य स्वभावः कः? तस्य कोकः इत्यपि नामान्तरम् अस्ति, कोकः इति। एवं चन्द्रस्य जो तद् भिन्नं। चक्रवाकः सर्वदापि प्रियया सह भवेयम् इति चिन्तयति, परन्तु रात्रौ प्रियया सह भवितुं नार्हति। समीपे एव प्रिया अस्ति चेदपि सः न अवगच्छति अत्रैव मम प्रिया अस्ति इति, तस्य न दृश्यते। अतः सर्वदा रात्रौ चक्रवाकः उच्चैः शब्दं करोति खलु। एतद् कुत्र वर्णितं? सर्वत्र काव्येषु वर्णितं। अभिज्ञानशाकुन्तलेऽपि तृतीयाङ्कस्य अन्ते आगच्छतु चक्रवाकमिथुनम्। इदानीं किं वियोगशब्दं कुर्वन् अस्ति इति यदा वदति तद् कस्य सूचनं? सायङ्कालः जातः इत्यस्य सूचनं भवति अभिज्ञानशाकुन्तलनाटके। अतः सर्वदापि सायङ्कालः जातः इत्यस्य सूचनं चक्रवाकपक्षिणः रोदनादेव यच्छन्ति। एकं श्लोकं पश्यामः। कुवलयानन्दे एषः श्लोकः अस्ति नैषधीयचरितस्य। पूरं विधोर्वर्धयितुं पयोधेः शङ्केयमेणाङ्कमणिं कियन्ति पयांसि दोग्धिप्रियविप्रयोगे सशोकशोकी नयने कियन्ति। तदेकमेव पदं भवेत्, सशोकशोकी नयने इति। सशोकशोकी न, तत् कोकी कोकी इति भवेत्।
शोकी इति अभवत्। शशोक कोकी नयने कियन्ति इति पठितवन्तः वा एतं श्लोकं? न। अस्तु, अन्यः एकः कविसमयः अपि अत्र अस्ति, अतः एव एतं श्लोकम् अहं लिखितवान्। चन्द्रकान्तमणिः सूर्यकान्तमणिः इति मणिद्वयमस्ति अथवा शिलाद्वयमस्ति। चन्द्रकान्तशिला सूर्यकान्तशिला इति उभयथा अपि व्यवहारः अस्ति। तयोः वैशिष्ट्यं किं? चन्द्रकान्तशिला किं भवति? शैत्यं भवति इति एकः अंशः। अतः न्यायशास्त्रं ये किञ्चित् पठितवन्तः तेपि जानन्ति तत् किम्? अग्नेः लक्षणं किम् उक्तमस्ति? तेजसः लक्षणम् उष्णस्पर्शवत्वं खलु। यदा सः चन्द्रकान्तमणि भवति सः प्रतिबन्धकः भवति, अतः प्रतिबन्धकाभावः भवेत् इति सर्वम् अस्ति। अत्र चन्द्रकान्तमणेः अन्यः अपि एकः विचारः अस्ति, साहित्यिकाः तदा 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 वदन्ति। कः विशेषः तस्य चन्द्रकान्तमणेः? रात्रौ किं भवति तद्? द्रवति। यद्यपि शिला रात्रौ चन्द्रस्य किरणाः यदा तस्य उपरि पतन्ति तदानीं द्रवति, द्रवरूपं प्राप्नोति, जलरूपं भवति। अतः एव कविः वदति समुद्रः वर्धते, उपरि उपरि आगच्छति। कदा? कस्यां रात्रौ? प्रतिदिनं वा? शुक्लपक्षे पूर्णिमा रात्रौ यदा चन्द्रः भवति, पूर्णचन्द्रः आकाशे भवति, तदानीं किं भवति? समुद्रः वर्धते इति कवयः अपि वर्णयन्ति, तत् सत्यमपि। कविसमयः न सः, सत्यमेव। तस्य कारणम् अत्र कविः एवं कल्पयति। चन्द्रः किं करोति? अहं समुद्रं वर्धयेयम् इति चिन्तयन् एणाङ्कमणिं, कियन्ति एणाङ्कमणिं दोग्धि। दोग्धि इत्यस्य अर्थः दोहनं। पशोः सकाशात् दुग्धस्वीकरणं, धेनोः सकाशात् दोहनं। तदानीं यदा दोहनं क्रियते दुग्धं भवति खलु, अथवा द्रववस्तु अधिकं भवति लोके। एवं समुद्रस्य वर्धनं कर्तुं, समुद्रे इतोपि जलं पूरयितुं द्रववस्तु किमपि आवश्यकं, समुद्रस्य वर्धनं भवेत् इत्युक्ते इति कृत्वा चन्द्रः किं दोग्धि? एणाङ्कमणिं दोग्धि। एणाङ्कमणिम् इत्युक्ते चन्द्रकान्तमणिम्। एणाङ्कः चन्द्रः, एणाङ्कमणि चन्द्रमणिः, चन्द्रकान्तमणिः। चन्द्रकान्तमणिं दोग्धि, चन्द्रकान्तमणिं द्रवरूपं करोति इति। पुनः द्वितीयमपि वदति, अत्रापि कविसमयः अस्ति। पयांसि दोग्धि प्रिय विप्रयोगे सशोक कोकी नयने कियन्ति। शोकी न, तद् कोकी इति भवेत्। सशोक कोकी नयने दोग्धि। नयने दोग्धि इत्यस्य अर्थः कः? रोदनं कारयति इत्यर्थः। यदा चन्द्रः आगच्छति तदानीमेव खलु कः रोदनं करोति? चक्रवाकः। चक्रवाकस्य कोकी इति नाम अस्ति। एवम् एषः कविसमयः। चक्रवाकः यदा चन्द्रोदयः भवति तदा रोदिति इति। एतदस्माभिः स्मर्तव्यं। चकारात् पक्षित्रयमस्ति, तेषु प्रथमः चक्रवाकः। सः किं करोति? चन्द्रोदये सति रोदिति इति। एतस्य तदेव। पयांसि दोग्धि प्रिय विप्रयोगे सशोक कोकी नयने कियन्ति। कोकी नयने पयांसि दोग्धि इति। कोकी नयने इत्यपि द्वितीया विभक्ति, पयांसि इत्यपि द्वितीया विभक्ति। वयं यदा कारकप्रकरणं पठामः तदा एकं सूत्रं पठामः, अकथितञ्च इति। गां दोग्धि पयः इति उदाहरणं प्रसिद्धम् अस्ति, जानन्ति खलु? भवन्तः व्याकरणं पठितवन्तः वा एतत् सूत्रम् अकथितञ्च इति? सर्वे भवतु। तत्र गोः पयः दोग्धि इति पञ्चमी विभक्तिस्थाने द्वितीया विभक्ति कृता। अत्रापि तथैव। सशोक कोकी नयनाभ्यां पयांसि दोग्धि। कः? अयम्। अयम् इत्युक्ते चन्द्रः इत्यर्थः। अत्र विधुः इति अस्ति खलु। पूरं विधुर्वर्धयितुं, विधोः न, विधुर्वर्धयितुम् इति। पूरं विधुर्वर्धयितुं पयोधेः शङ्केयमेणाङ्कमणिं कियन्ति। पयांसि दोग्धि प्रिय विप्रयोगे
सशोक कोकी नयने कियन्ति इति श्लोकः। एतेन चक्रवाकपक्षी किं करोति रात्रौ? चंद्रोदये सति रोदिति। चक्रवाकपक्षिणः वैशिष्ट्यं किं तर्हि? इच्छति सदा, परन्तु रात्रौ भवितुं न शक्नोति, अतः रोदिति इति। एवं कस्य पक्षिणः वैशिष्ट्यं? चक्रवाक। एवं चक्रवाक इति एकः पक्षी चकारतः आरभ्यते, साहित्यिकैः सर्वदा अस्माभिः स्मरणीयः। द्वितीयः पक्षी अस्ति चातकः। एतस्य बहु प्रसिद्ध उदाहरणम् अस्ति, तदेव दर्शयामि। चातकस्य वैशिष्ट्यं किं जानीयुः भवन्तः? मेघादेव जलं पिबति। भूमौ पतति चेत् जलं न पिबति। कस्यापि गृहं गत्वा मम कृते एक कूपी जलं ददातु इति न पृच्छति। साक्षात् मेघात् यत् जलं पतति तदेव पातुम् इच्छति इति। एतद् बहु प्रसिद्ध श्लोकः एषः, पठन्तु एकवारम्। इति सम्यक्। तर्हि एतस्य श्लोकस्य पठनात् वयं किं ज्ञातुं शक्नुमः? चातकस्य वैशिष्ट्यं किं? मेघादेव साक्षात्। केचन एतस्य श्लोकस्य अर्थं न जानन्ति, अतः ये जानन्ति ते वक्तुं प्रयासं कुर्वन्तु सरलवाक्यैः। कः कम् उद्दिश्य वदति, किम् इति वदति इति। राहुल वदति वा? बहु प्रसिद्ध श्लोकः खलु एषः। नीतिशतके नीतिशतकं प्राक्शास्त्री कक्षायामेव पठितम्। अत्र आगत्य वदतु किञ्चित्, मैक् द्वारा सर्वे शृण्वन्ति। हे मित्र चातक, सावधान मनसा सावधानतया एकक्षणं शृणोतु। अम्बोदा बहवो आकाशे बहवः गगनः सन्ति। अम्बोदा आकाशे बहवः अम्बोधाः सन्ति, परन्तु अम्बोधा मेघः अमेघाः इति। परन्तु सर्वेपि एतादृश नास्ति। अतः केचित् वृष्टिभिराद्रयन्ति वसुधां गर्जन्ति केचित् वृथा। अतः सर्वेपि एतादृश नास्ति। केचित् तु वृष्टि करोति परन्तु केचित् अम्बोध केचित् के किंचित मेघा तो केचन मेघा तो वृष्टि करोति परन्तु केचन व्यर्थमेव वृष्टिं कुर्वन्ति परन्तु केचन व्यर्थमेव गर्जन्ति। अतः सर्वेषां दृष्ट्वा यं यं पश्यति तस्य तस्य ब्रूतो मा ब्रूहि दीनं वचः। सर्वेषां दृष्ट्वा दीनं मा भवतु इति कं वदति कविः? चातकं वदति। अस्तु, अत्र अन्यः अलङ्कारः अस्ति, अन्यम् उद्दिश्य वदति इति सर्वमस्ति, तदधुना अस्माकं नावश्यकम्, अतः न वदामि। अत्र चातकस्य स्वभावः ज्ञायते। चातकस्य कः स्वभावः तर्हि? साक्षात् मेघादेव जलं पिबति। रात्रौ प्रियया सह विप्रयोगम् अनुभवति। सः कः पक्षी? चक्रवाक पक्षी। मेघतः साक्षात् जलं पिबति। सः कः? चातकः पक्षी। अन्यः एकः पक्षी अस्ति चकोरः इति। तस्य किं वैशिष्ट्यम्? चन्द्रस्य तस्य च सम्बन्धः अस्ति। कीदृशः सम्बन्धः? एषः अपि कविसमयः एकः। चन्द्रज्योत्स्नां पिबति सः इति। चकोरः चन्द्रज्योत्स्नां पिबति इति। एतस्य एकः अप्रसिद्धः श्लोकः अस्ति, भवन्तः प्रायः न जानन्ति। चन्द्रस्य श्रेष्ठता कथमस्ति इति यदा वर्णयति कविः,
तदानीम् एतं श्लोकं वदति। येषामुत्क्रमितुं परस्परमपि छायालवो न क्षमः तानि स्वैरमुडूनि भान्तु शतशः स्तैः किं निशायाः फलम्। श्लाघ्यः शीतकरः चकोरवनिता पीतावशेषैः करैः येनाकाशमधिष्ठितेन सहसा तस्यास्तमो हन्यते। चन्द्रस्य वर्णनमिदं। चन्द्रः श्रेष्ठः अस्ति नक्षत्राणाम् अपेक्षया। कथं? नक्षत्राणि बहूनि सन्ति आकाशे, कति इति वयं गणयितुमेव न शक्नुमः, परन्तु तेषां प्रकाशः कियान् अस्ति? नास्ति एव, अल्पः प्रकाशः। परस्परमपि उत्क्रमितुं छायालवः न क्षमः। एवं परस्परम् अपि स्वस्य प्रकाशः अन्य नक्षत्रपर्यन्तम् अपि न गच्छति, भूमिपर्यन्तं कथम् आगच्छति इति तात्पर्यम्। विज्ञानं पश्यामः चेत् नक्षत्राणि बहु दूरे भवन्ति, तत्सर्वम् अस्ति एव, तत् किञ्चित् दूरे स्थापयामः। यदा वयं कविसमयस्य चिन्तनं कुर्मः विज्ञानं दूरे स्थापयामः, नो चेत् पायसे शिलाखण्डः इव भवति। एवं किं नक्षत्राणाम् अत्यल्पप्रकाशः। श्लाघ्यः शीतकरः। शीतकरः कः? चन्द्रः। सः कीदृशः? चकोरवनिता पीतावशेषैः करैः। करैः इत्युक्ते अत्र हस्तैः इति नार्थः, किरणैः इत्यर्थः। किरणः इत्यर्थः अस्ति। आकाशमधिष्ठितेन सहसा तस्यास्तमो हन्यते। तस्या इत्युक्ते निशायाः, आकाशस्य अथवा निशायाः तमः हन्यते। रात्रौ अंधकारनाशः केन भवति? चन्द्रेण भवति इति कारणतः एषः कविः वदति येनाकाशमधिष्ठितेन सहसा तस्यास्तमो हन्यते। कीदृशेन चन्द्रेण? चकोरवनिता पीतावशेषैः करैः हन्यते। कैः? चकोराः बहु पिबन्ति किं? चन्द्रस्य प्रकाशं। बहु प्रकाशः चन्द्रस्य चकोराणाम् उदरे एव अस्ति। तथापि अवशिष्टप्रकाशेन किं करोति? आकाशस्य तमः नाशयति इति कविः अत्र वदति। अत्र कः कविसमयः आश्रितः? चकोराः चन्द्रकिरणान् एव पिबन्ति इति कविसमयम् आश्रित्य किं चन्द्रस्य वर्णनं कृतम्। एवं साहित्यिकानाम् अस्माकं त्रयः पक्षिणः एते बहु प्रसिद्धाः सन्ति। एकैकस्यापि पक्षिणः वैशिष्ट्यं वक्तव्यम् इदानीं। चकोरस्य वैशिष्ट्यं किम्? चन्द्रस्य किरणान् पिबति इति। अस्तु भवतु। चक्रवाकस्य वैशिष्ट्यं किम्? चन्द्रोदये सति रोदिति इति। एवं चातकस्य वैशिष्ट्यं मेघात् साक्षात् जलं पिबति इति। अस्माकं चक्रवाक इत्यत्र बहु भ्रमः न भवति, यतोहि तत्र 4 अक्षराणि सन्ति, परन्तु चातकस्य चकोरस्य च भ्रमः भवति। चकोरः मेघजलं पिबति वा चन्द्रकिरणान् पिबति वा? चातकः मेघात् जलं पिबति। अतः एषः श्लोकः सर्वदा स्मर्तव्यः। एकः स्मर्यते चेत् पर्याप्तं। किं? रे रे चातक सावधान मनसा। एतस्य श्लोकस्य आधारेण किं सर्वदा स्मर्तुं शक्नुमः? चातकः किं करोति? मेघान् पिबति। तर्हि चन्द्रिकां पिबति कः? चकोरः। अत्र सन्देहः नास्ति, पुनः विस्मरणं न भविष्यति खलु। चन्द्रस्य विषये अन्यश्लोकाः स्युः, भवन्तः तद् अन्विष्यन्तु। अन्यत्र बहु श्लोकाः एतादृशाः लभ्यन्ते। अनन्तरं चक्रवाकविषये अपि अभिज्ञानशाकुन्तलस्य 3. अङ्के एकः प्रसङ्गः अस्ति चक्रवाकस्य। 4th अङ्के एकः श्लोकः अस्ति। कदाचित् सर्वेषु पुस्तकेषु न स्यात् पाठान्तरकारणतः। 4th अङ्के एकः श्लोकः अस्ति चातकविषये, चक्रवाकविषये। तद् स्मरन्तु न दृष्ट्वा आगच्छन्तु। तद् गृहकार्यमस्ति। कुत्र अस्ति इत्यपि उक्तवान्। यदि भवतां हस्ते अभिज्ञानशाकुन्तलम् अस्ति, एकवारं धूलिं निष्कास्य 4th अङ्कं दृष्ट्वा तत्र चक्रवाकविषये
कः श्लोकः अस्ति, संस्कृतेन अस्ति वा प्राकृतेन अस्ति वा इति किञ्चित् दृष्ट्वा भवन्तः वदन्तु श्वः आगत्य। अस्तु, अत एव अहं तं श्लोकम् अत्र न लिखितवान् इति। अनन्तरं चकोरविषये अन्यमेकं श्लोकम् अन्विष्यन्तु। चक्रवाकस्य विषये तु उक्तवान्, चातकविषये एतं श्लोकं कण्ठस्थीकुर्वन्तु, चक्रवाकविषये चकोरविषये अन्यमेकं श्लोकम् अन्विष्यन्तु इति। लघु कार्यमेव कुत्र अस्ति इत्यपि उक्तवान्, केवलम् अन्विष्य लेखनीयं तावदेव। अतः एकनिमेषस्य कार्यं भवतां। चतुर्थ अङ्के अस्ति आहत्य, भवतु। तर्हि अग्रिमसत्रे अग्रिमान् शक्यते वा? अस्तु, अग्रे किञ्चित् पश्यामः। तर्हि एवं यदा पक्षिणां विषये पश्यामः, अन्यपक्षिणः अपि तेषां स्वभावः अपि अस्माकं साहित्ये विशिष्टः अस्ति। अतः तान् किञ्चित् अनुवर्तयामः। कोकिलः पक्षी, तस्य वैशिष्ट्यद्वयम् अहं नीलवर्णेन तद् लिखितवान्। किं? वसन्तमासे एव कूजति इति एकं वैशिष्ट्यम्, आम्रवृक्षे वसति इति अपरं वैशिष्ट्यम्। एतद्वयमपि सत्यं न, कविसमयः। यतोहि कोकिलः यत्र कुत्रापि उषितुं शक्नोति, आम्रवृक्षः यत्र नास्ति तत्रापि कोकिलः भवति, परन्तु कवयः किं वर्णयन्ति? आम्रवृक्षे एव भवति, अन्यत्र न भवति इति कवयः वर्णयन्ति। अत्र पश्यतु, अन्योक्तिमुक्तिमाला इति अस्ति, तत्र एषः श्लोकः अस्ति। कलकण्ठ यथा शोभा सहकारे भवद्गिरः, खदिरेव पलाशेव। बहु सरलः श्लोकः, भवद्भिः एव अर्थः अपि वक्तव्यः। अत्र पश्यामि अहम्। अग्रे किं वदति? कलकण्ठ इति सम्बोधनं। कल इत्युक्ते मधुर। हे मधुरकण्ठ कोकिला, भवतः सहकारे शोभा यथा भवति तथा भवान् खदिरवृक्षे, खदिरवृक्षे इत्युक्ते कण्टकावृतः एकः वृक्षः, यस्य वृक्षस्य समिधः उपयोगः होमेषु भवति। पलाशः अपि तादृशः एव। खदिरेव पलाशेव, किं तथा ते? खदिरेव पलाशेव, किं तथा स्यात् विचारय। इत्युक्ते भवान् सर्वदापि कुत्र उपविशतु इति कवि वदति? सहकारे। सहकारो नाम, सहकारवृक्षः नाम कः वृक्षः? आम्रवृक्षः, खदिरवृक्षः न। सहकारवृक्षः आम्रवृक्षः। अतः सर्वदापि कुत्र वसति इति एषः? आम्रवृक्षे एव वसति इति। एवं खदिरेव पलाशेव, किं तथा स्याद् विचारय। भवान् कुत्र उपविशति चेदेव शोभा भवति? आम्रवृक्षे उपविशति चेदेव इति वदति। पक्वं चूतफलं भुक्त्वा गर्वाद् गायति कोकिलः, पीत्वा कर्दमपानीयं भेको भकभकायते। किमर्थं मधुरं गायति इति वदति? सः किं पिबति, किं खादति? तत्र आम्रवृक्षे उपविश्य आम्रपर्णानि आम्रफलानि एव खादति। तदेव उक्तं। पक्वं चूतफलं भुक्त्वा गर्वात् गायति कोकिलः। कोकिलः गर्वात् गायति, परन्तु पीत्वा कर्दमपानीयं। कर्दम नाम कः अर्थः? भेकः नाम कः अर्थः? भेकः मण्डूकः। उच्चैः वदन्तु, जानन्ति भवन्तः, न उक्तवन्तः। भेकः कः? मण्डूकः। कर्दम नाम? कर्दमः पङ्कः। एतदपि जानन्ति, इदानीम् अय्यो इति वदन्ति। एवं पीत्वा कर्दमपानीयं भेको भकभकायते। भकभकायते इत्यस्य अर्थः नास्ति। मण्डूकः तथा स्वरं करोति इति। अत्रापि कविसमयः प्रयुक्तः। किं? पक्वं चूतफलं भुक्त्वा, आम्रवृक्षे एव कोकिलः तिष्ठति, आम्रफलम् एव खादति इति। एवं साधु साधु कृतं मौनं कोकिले प्रावृषित्वया, दर्दुरा यत्र भाषन्ते कथं तव सुभाषितम् इति उक्तं। पश्यतु, कोकिलः वसन्तमासे एव कूजति।
प्रावृड् मासः इत्युक्ते कः? मेघदूते बहुवारं प्रावृषि प्रावृषि इति आगतमस्ति खलु. प्रावृट् कः? वर्षा ऋतु. वर्षा ऋतौ कोकिलः न गायति इति कविसमयः. तं कविसमयम् उपयुज्य तत् सम्यक् अस्ति इति वदति कविः. किं? साधु साधु कृतं मौनं. सम्यगेव कृतं मौनं. किमर्थं? कोकिले प्रावृषित्वया. कोकिला इति स्त्रीलिङ्गम् अत्र, तत्र कोकिले इति उक्तम्. दर्दुरा यत्र भाषन्ते. दर्दुरा इत्युक्ते अपि भेकाः. भेका इत्युक्ते मण्डुकाः. ते यत्र भाषन्ते पकपकरूपेण कथं तव सुभाषितम् इत्यस्य अर्थः यत्र कर्कशवाक्यानि एव श्रूयन्ते तत्र सुन्दरवाक्यानि, उत्तमवाक्यानि, मधुरवाक्यानि उक्त्वा प्रयोजनं नास्ति इति वक्तुम् उदाहरणम् एतद् ददाति. तत्रापि कविसमयः अस्ति. पश्यतु किं? केवल वसन्ते कोकिलध्वनिः श्रूयते इति. इदानीं वसन्तमासः नास्ति, तथापि कुत्रचित् श्रूयते लोके, परन्तु केवल वसन्ते गायति इति. प्रावृषि मौनं तिष्ठति इति वदति. अग्रे नविना मधुमासेन ह्यन्तरं पिककाकयोः वसन्ते च पुनः प्राप्ते काकः काकः पिकः पिकः. तत्तु अन्य सुभाषितमपि बहु प्रसिद्धमस्ति. किं? काकः कृष्णः पिकः कृष्णः को भेदः पिककाकयोः वसन्तकाले सम्प्राप्ते काकः काकः पिकः पिकः इति अस्ति. अत्रापि वसन्तकाले एव कोकिलः गायति इति कविसमयः उक्तः. पक्षिणां विषयमाश्रित्य इदानीं कविसमयं वदन्नस्मि. कविसमयः कः उक्तः? अत्र कोकिलविषये कविसमयद्वयं. किम्? वसन्तमासे एव कूजति, आम्रवृक्षे एव वसति. तस्य एते श्लोकाः उदाहरणरूपेण. एकवारं मन्दं पठितुं शक्नुमः वा? कलकण्ठ यथा शोभा सहकारे भवद्गिरः खदिरे वा पलाशे वा किं तथा स्याद्विचारय पक्वं चूतफलं भुक्त्वा गर्वाद् गायति कोकिलः पीत्वा कर्दमपानीयं भेको भकभकायते साधु साधु कृतं मौनं कोकिले प्रावृषित्वया दर्दुरा यत्र भाषन्ते. अग्रेपि अस्ति रसाल. अत्र किं वदति? आम्रवृक्षे कोकिलः वसति इति कविसमयः, परन्तु आम्रवृक्षे अन्ये न वसन्ति इति नास्ति. कोकिलः अन्यत्र न वसति इति कवयः वर्णयन्ति. आम्रवृक्षे अन्ये उषितुं शक्नुवन्ति. अतः एषा वदति रसालशिखरासीनाः. रसालतरुः, रसालवृक्षः इत्युक्ते कः? आम्रवृक्षः. पूर्वं जानन्ति स्म वा? इदानीं किं सन्दर्भतः उक्तं वा? सम्यगेव, आम्रवृक्षः एव सन्दर्भतः उक्तं चेदपि सम्यगेव. आम्रवृक्षः कुत्र उपविशति? रसालशिखरासीन आम्रवृक्षे सन्तु सन्तु पतत्रिणः. पतत्रि इत्युक्ते अन्यपक्षिणः. ते सन्तु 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 भवन्तु नाम, परन्तु तन्मञ्जरी रसास्वाद बिन्दुरे कः कुहूमुखः. कोकिलस्य शब्दः कीदृशः भवति? कुहू इति भवति, अतः सः कुहूमुखः. तन्मञ्जरी इत्युक्ते आम्रमञ्जरी, आम्रस्य यत् किं पुष्पं भवति, पुष्पाणां गुच्छं, तस्य रसास्वादम् अहं तदापि उक्तवान्. आम्रफलानि खादति, आम्रपुष्पाणि खादति सः. तस्य रसास्वादं कर्तुं कोकिलः एव क्षमः. अन्ये पक्षिणः तद् न खादन्ति, कोकिलः एव खादति इति वदति कविः. अतः गुणिनं गुणयति गुणवान्. गुणिनं गुणवान् गुणयति. इतरः तत्र वराकः. वराकः इत्युक्ते अत्र धूर्ता इत्यर्थः. इतरः गुणिनं न पश्यति एव. यथा सहकाराङ्कुर रसिकः कोकिल एव न काकः. पश्यतु, सहकारस्य अंकुरं, सहकारः नाम कः वृक्षः? आम्रवृक्षः. तस्य अंकुर रसिकः कः भवति? कोकिलः एव भवति.
काकः न भवति इति काककोकिलयोः मध्ये बहु भेदान् दर्शितवान्। कोकिलविषये यः कविसमयः अस्ति सः सर्वोऽपि अत्र कविना उक्तः इति। तर्हि अत्र आम्र इत्यस्य पर्यायपदानि कानि कानि प्रयुक्तानि? रसाल पूर्वं सहकार उत्तमम्, अनन्तरं अत्र अस्ति खलु एवं कोकिलविषये तर्हि कः कविसमयः अस्माभिः पठितः? वसन्तसमये उपजति आम्रवृक्षे एव वसति इति। तस्य उदाहरणरूपेण पद्यं यत् पठितं तत् पुनः एकवारं पठामः। कलकण्ठ यथा शोभा अग्रे पश्यामः। इतोपि बहवः कविसमयाः पक्षिविषये सन्ति, तत् पश्यामः। अनन्तरं भवन्तः अपि द्रक्ष्यन्ति गृहे। धन्यवादाः। निश्चितरूपेण अस्माकं सर्वेपि छात्राः लाभान्विताः दत्तचित्ताः च दृश्यन्ते, यतोहि प्रायोगिकम् अध्ययनमिदं जायमानमस्ति सम्यक्तया प्रतीयते। अतः धन्यवादाः पुनरेकवारम्। अधुना 15 निमेषानां विरामः। तत्र पानीयं स्वीकृत्य पुनरत्र आगन्तव्यं। भवद्भिः सर्वैः 11:15 सद्यः एव अत्र आगन्तव्यं। पुनः यद् गृहकार्यं दत्तमासीत् तद्विषये गृहकार्यदर्शनं भविष्यति सर्वेषाम्। अतः एतत् श्रुत्वा इतस्ततः न गन्तव्यं, यतोहि उपस्थितिपत्रकाधारेण वयं सर्वेषां गृहकार्यं पश्यामः। अतः पुनरेकवारं सर्वैः अत्र 11:15 भाव्यम्। धन्यवादाः।